ॐ आचम्या पूर्वोक्त एवं गुणविशेषण विशिष्टायां शुभतिथौ तत्तत्कर्माख्यं कर्म करिष्यमाणस्तदङ्गत्वेन तदादौ देवताह्वानाख्यं कर्म करिष्ये कांस्यपात्रे तण्डुलताम्बूलहिरण्यादिकं गृहीत्वा परिषदं त्रिः प्रदक्षिणीकृत्य नमो महद्भ्यो नमो अर्भकेभ्यो नमो युवभ्यो नम आशिनेभ्यः विजामदेवानि यदि शक्नवाममाज्याय सश्यं समावृक्षिदेवा अत्र देवताः नान्दीमुखाः नान्दी वृद्धप्रपितामही वृद्धपितामही वृद्धमातरः गोत्राः सत्यवसुसंज्ञकविश्वे देवाः नान्दीमुखाः नान्दी वृद्धप्रपितामहा वृद्धपितामहा वृद्धपितरः गोत्राः सत्यवसुसंज्ञकविश्वे देवाः नान्दीमुखाः नान्दी वृद्धमाता महावृद्धमातः पिता महावृद्धमातः प्रपितामहाः सदाराः गोत्राः सत्यवसुसंज्ञकविश्वे देवाः नान्दीमुखाः नान्दी उभाभ्यामुभाभ्यागुं सत्यवसुसंज्ञकविश्वे देवाश्च गृहसिद्धमन्नं परमान्न प्रमुखमुभयात्मकदैविकं श्वः परश्वो वा भोजयिष्ये नान्दी वृद्धप्रपितामह्यः प्रियन्तां नान्दी वृद्धपितामह्यः प्रियन्तां नान्दी वृद्धमातरः प्रियन्तां सत्यवसुसंज्ञकविश्वे देवाश्च प्रियन्तां नान्दी वृद्धप्रपितामहाः प्रियन्तां नान्दी वृद्धपितामहाः प्रियन्तां नान्दी वृद्धपितरः